ॐ खड्गं चक्रगदेषु चापपरिगान् छूलम्बुशुण्डिं शिरः शङ्खं सन्दधतिं करे स्त्रीनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्यपाददशकां सेवे महाकालिकां यामस्तुस्तुपिते हरौ कमलजो हन्तुं मधुं नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूरयतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्तरे पूर्वं चैत्रवंशः समुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजः पुत्रानि वोरसान् बभूवुः शत्रवो भूपः कोलाविध्वंसिनिस्तदा तस्य तेरभवद्युद्धः मतिप्रबलदण्डिनः न्यूनेरपि शतेर्युद्धे कोलाविध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तेस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दृष्टिर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगव्याव्याजेन रतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्राश्रममद्राक्षित् द्विजवर्यस्य मेधसः प्रसन्तस्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थो कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरं तस्मिन् मुनिवराश्रमे सोचिन्तय तदा तत्र ममत्वा कृष्णचेतनः मत्पूर्वे पालितं पूर्वं मया हीनं पुरुं हि तत् मद्भृत्यस्तेरसद्रुत्रेर्धर्मतः पाल्यते न वा न जाने सप्रधानो मे शूरहस्ति सदा मदः मम वैरीव संयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्यन्यमहिभृताम् असम्यज्ञस्य शीलेस्तेः कुर्वद्भिः सततं व्ययम् सञ्चितः सोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिव तत्र विप्राश्रमाभ्यासे वेश्यमेकं ददर्शसः सपृष्टस्तेन कस्तं भो हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच शतं वेश्यः प्रसयावरतो रूपं वेश्य उवाच समाधिर्नाम वेश्योः मुत्पन्नो धनिनां कुले पुत्रदारेर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनिर्दारेः पुत्ररादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेम मक्षेकं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्तः किं नु मे श्रुताः राजोवाच ये निर्रस्तो भवाप्लुप्तेः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेह मनोबध्नाति मानसं वेश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यः सत्यज्य पितृस्नेहं धनलुब्धिर्निराकृतः पतिस्वजनहार्दं च हार्दिते स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रणवं चीतं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दोर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तो संहितो विप्र तं मुनिसमुपस्थितो समाधिर्नाम वेश्योषो स च पार्थिवसत्तमः
कृत्वा तूतो यथा ज्ञानं यथार्हं तेन संविदम् उपविष्टो कथः काशिश्चक्रतु वेश्य पार्थिवो राजोवाच भगवंस्त्वामहं पृष्टु मिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराजस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाग्नस्य किमेतन्मुनिषत्तम अयं च निकृतः पुत्रेर्दारेर्भृत्येस्तथोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो द्रष्टदोषेऽपि विषये मम त्वाकृष्णमानसो तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवेत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्दः प्राणिनः केचिद्रात्रावन्तास्तथा परे केचिदिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्य तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षान्दृतान् मोहाद् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्र साभिलाषः सुतान् प्रति लोभात् प्रत्युपकाराय न निवेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरश्चेषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया परयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरं शेषा प्रसन्ना वरदा ऋणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सेवे सर्वेश्वरेश्वरी। राजोवाच भगवान् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वतो ब्रह्माविदाम्बर। ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थं माविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्येकारणविकृते आस्तिर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा दावसुरो घोरो विख्यातो मधुकेटभो विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतो सनाभे कमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोगनिद्रां तामेकाग्रहृदये स्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वसत्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृन्ति रूपान्ते जगतोऽस्य जगन्मये
महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरीस्त्वं वृस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं क्षान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाण कुसुण्डी परिधायुधा सौम्या सौम्यतरा शेष सौम्ये बृहस्पति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा या त्वया जगत्त्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसंनीतः कस्तोस्तोतुमिहेश्वरः विष्णुः शरीरग्रहण महमीशान एव च कारितास्ते यतोतस्त्वं कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावेश्वे रुदारेर्देवी संस्तुता मोहयेतो दुरादर्शा वसूरो मधुकेटभौ प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरो ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकेटभो नेत्रस्य नासिका बाहु हृदयेऽप्यस्तथो रसः निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उतस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेहि शयना ततः सददृशे च तो मधुकेटभो दूरात्माना वती वीर्यपराक्रमो क्रोधरक्तेषणावत्तुं ब्रह्माणं जनितद्युमो समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मन्तो महामायाविमोहितो उक्तवन्तवरस्मत्तो व्रियतामिति केशवम् श्रीभगवान् उवाच भवेतामद्य मे तुष्टो मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वि सलीलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयुः शृणु वदामि ते ऐं ॐ